गंगावाचस्वरेन्द्रियं आयुर्गामार्गसिद्धये प्रथमं वक्रतुण्डं च एकदण्डं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजभक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विघ्नमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टकं भालचन्द्रं च धर्मं विनायकम् एकादशं भगवतं द्वादशं लोकजाननं द्वादशैतानि नामानि त्रिशन्त्यं जप पठे नर तच्च विघ्नाभयं तस्य सर्वसिद्धिं करं पराम् लवदे विद्यां धनादि लवदे धनं पुत्रादि लवदे पुत्रां मोक्षादि लवदे गते जपेत् गणपति स्तोत्रं षड्भिरमास फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशय ब्रह्मणे व्यक्त्या लिखितवाय समर्पये तस्य विद्या